श्री नमः नम नारदुच्च प्रणम्य शीर्षा दौरीपुत्र विनायक भक्तावास स्मरे नित्य आयुत्म सिद्धे प्रथम वक्र तोमच द्वितयक तृतीय कृष्णपींगाक्ष गजवक्रम चतुर्दक लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूर्णवर्णं तताष्टकं नववं भालचन्द्रं च दशवन्तु विनायका एकादशे गणपतेय द्वादशे तु गजानना द्वादशे ताहि नामानि निसन्धेयं पटेन्दरा न च विघ्नभयं तस्य सर्वसिद्धिं करं प्रभोत् विद्यार्थी लभते विद्या धनार्थी लभते धन पुत्रार्थी लभते पुत्र मोक्षार्थी लभते गतिं जपे गणपति स्तोत्रं शर्मिर्बासे फलं प्रवेत् संवत्सरेण सिद्धिं च लभते नात्र अष्टभ्यो ब्राह्मणो वेच्च लिखित्वा ये समर्पयेत् तस्य सर्वा भवे सर्वा गणेशस्य प्रसादता इति श्रीनारदपुराणि सङ्कटनाशकमहागणपतिस्तोत्रं सम्पूर्णं श्रीगजानना प्रणमस्तुष्वम्भू श्रीगणेशाय नमः ओन गणपत नमो नम श्री सिद्धि विनायक नमो नम अष्टविनायक नमो नम गणपतिप्पा मोरिया गणपत नमो नम श्री विनायक नमो नम अष्टविनायक नमो नम बाप्पा मोरिया ॐ गणपतये नमो नमः श्री सिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपतिबाप्पा मोरया ॐ गणपतये नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बाप्पा मोरया ॐ गं गणपतये नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपतिबाप्पा मोरया ॐ गं गणपतये नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपतिबाप्पा मोरया ॐ गन् गणपतये नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपतिबाप्पा मोरया ॐ गन् गणपतये नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपतिबाप्पा मोरया ॐ गन् गणपतये नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपतिबाप्पा मोरया ॐ गन् गणपतये नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपतिबाप्पा मोरया Dan padi, Bapak Moria.